chapter 1, sloka 6. युधा मन्युश्च विक्रान्तः युधा मन्युश्च विक्रान्तः युधा मन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् उत्तमौजाश्च वीर्यवान् उत्तमौजाश्च वीर्यवान् युधा मन्युश्च विक्रान्तः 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 उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः सर्व एव महारथाः सर्व एव महारथाः सौभद्रो द्रौपदेयाश्च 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 सर्व एव महारथाः युधा मन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.